అదిగో ఒంటిమిట్ట కోవెల ఇదిగో కనుగొనుడి. అదిగో ఒంటిమిట్ట కోవెల ఇదిగో కనుగొనుడి. ప్రతితులు సీతారామ లక్ష్మణులు పృథివి చరించుచు వెలసిన నగరం. శ్యామం స్మితాస్యం పృథుదీర్ఘహస్తం సరోజనేత్రం గజరాజయాత్రం వపుర్జగన్మంగళమేష దృగ్భ్యాం చిరాదయోధ్యాధిపతే శిషేవే. శ్రీరామచంద్రాయ నమః. రామాయ రామభద్రాయ రామచంద్రాయ వేధసే నాథాయ రఘునాథాయ సీతాయాః పతయే నమః. సీతాపతి ಶ್ರೀರಾಮಚಂದ್ರ ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ದೇವಾಲಯ ಒಂಟಿಮಿಟ್ಟ ಏಕಶಿಲಾನಗರ ಎಂಬುದಾಗಿ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಿರತಕ್ಕಂತಹದ್ದು. ಆ ಸ್ವಾಮಿಯ ಬ್ರಹ್ಮೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಟ್ಟಿರುವಂತಹದ್ದು. ತದಂಗವಾಗಿಯೇ ಆ ಸ್ವಾಮಿಯನ್ನು ಸಂತೋಷಗೊಳಿಸಲಿಕ್ಕಾಗಿ ಪುಷ್ಪ ಯಾಗ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಹಮ್ಮಿಕೊಳ್ಳಲಾಗಿದೆ. ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಸೀತಾ ಸಹಿತನಾಗಿರ್ತಕ್ಕಂತಹ ಲಕ್ಷ್ಮಣ ಸಹಿತನಾದಂತಹ ಕೋದಂಡರಾಮಸ್ವಾಮಿಗೆ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ಪುಷ್ಪಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಕ್ಕಂತಹದ್ದು ಯಾಗ ಅಂತ. ಪುಷ್ಪದ ಯಾಗ, ಅನೇಕ ವಿಧವಾದಂತಹ ಪುಷ್ಪಗಳು, ಒಂದೊಂದು ಪುಷ್ಪದಲ್ಲಿ ಒಂದೊಂದು ಗುಣ ಅನ್ನುವಂತಹದ್ದಿರ್ತದೆ. ಹೀಗೆ ಅನೇಕ ಗುಣಗಳಿಂದ ಕೂಡಿರತಕ್ಕಂತಹದ್ದು, ಮೃದುವಾಗಿ ಇರತಕ್ಕಂತಹದ್ದು. ಆ ಸ್ವಾಮಿಗೆ ಪತ್ರ ಪುಷ್ಪ ಫಲ ಇವುಗಳನ್ನು ಭಕ್ತಿಯಿಂದ ಸಮರ್ಪಣೆ ಮಾಡಿದರೆ ಸಾಕು, ಸಂತುಷ್ಟನಾಗ್ತಾನೆ. ಆ ನಿಟ್ಟಿನಲ್ಲಿ ಈಗ ಪತ್ರಗಳ ಸಮರ್ಪಣೆ, ತುಳಸಿ ದಳದ ಸಮರ್ಪಣೆ, ಹೀಗೆ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ತುಳಸಿ ಇಲ್ಲದ ಪೂಜೆ ವಲ್ಲನೋ ಹರಿಗೊಳ್ಳನೋ ಆ ಭಗವಂತನಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯವಾಗಿರ್ತಕ್ಕಂತಹದ್ದು ತುಳಸಿ. ಅಂತಹ ತುಳಸಿಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾ ಇದ್ದಾರೆ ಶ್ರೀರಾಮಚಂದ್ರ ಸ್ವಾಮಿಗೆ, ಶ್ರೀರಾಮಚಂದ್ರ ಪ್ರಭುವಿಗೆ, ಸೀತಾದೇವಿಗೆ ಹಾಗೂ ಲಕ್ಷ್ಮಣ ಸ್ವಾಮಿಗೆ. ತುಳಸಿಯ ಸಮರ್ಪಣೆ ಮಾಡಿದ ನಂತರ ಅನೇಕ ಭಾರಿ ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ಆ ಸ್ವಾಮಿಗೆ ತುಳಸಿ ಒಂದೇ ಅಲ್ಲ, ಇದಾದ ನಂತರ ಅನೇಕ ವಿಧವಾದಂತಹ ವಿಧವಾದಂತಹ ಪುಷ್ಪಗಳನ್ನು, ಮಲ್ಲಿಗೆಯ ಹೂವಾಗಬಹುದು, ಕನಕಾಂಬರಿ ಹೂವಾಗಬಹುದು, ಅಥವಾ ವಿವಿಧವಾದಂತಹ ಕೇದಿಗೆ ಹೂವು, ಇವುಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ಅತ್ಯಂತ ಅಧಿಕವಾದ ರೀತಿಯಲ್ಲಿಯೇ, ಸ್ವಲ್ಪ ಅಂತಲ್ಲ, ಅನೇಕ ಬುಟ್ಟಿಗಟ್ಟಲೆ ಆ ಹೂವುಗಳನ್ನು ತಂದು ಆ ಭಗವಂತನಿಗೆ ನಾಮಗಳನ್ನು ಉಚ್ಚರಿಸುತ್ತಾ ವೇದ ಮಂತ್ರವನ್ನು ಪಠಿಸುತ್ತಾ ಸಮರ್ಪಣೆ ಮಾಡ್ತಾ ಇರುವಂತಹದ್ದೇ. ಆ ಸ್ವಾಮಿಯನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಸ್ವಾಮಿಯ ನಾಮವನ್ನು ನಾವೆಲ್ಲರೂ ಕೇಳುತ್ತಾ ಪುಷ್ಪದ ಒಂದು ಅರ್ಚನೆ ಏನು ನಡೀತಾ ಇದೆ, ಅರ್ಚತ ಪ್ರಾರ್ಚತ ಪ್ರಿಯಮೇಧಾಸೋ ಅರ್ಚತ, ಆ ಸ್ವಾಮಿಯನ್ನು ಅರ್ಚಿಸಬೇಕಂತೆ. ಜ್ಞಾನಿಗಳು ಆ ಭಗವಂತನನ್ನು ಅನೇಕ ವಿಧವಾದ ರೀತಿಯಲ್ಲಿ ಅರ್ಚಿಸುತ್ತಾರೆ. ಪ್ರಸ್ತುತ ಈ ಪುಷ್ಪಯಾಗ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮದ ಮುಖಾಂತರ ಅರ್ಚನೆಯನ್ನು ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ವಿವಿಧವಾದಂತಹ ಪುಷ್ಪಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡೋದಕ್ಕಿಂತ ಪೂರ್ವದಲ್ಲಿ ಅತ್ಯಂತ ಪ್ರಿಯವಾಗಿರ್ತಕ್ಕಂತಹ ತುಳಸಿಯನ್ನು ಸಮರ್ಪಿಸ್ತಾ ಇರುವಂತಹ ದೃಶ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಈಗ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ತುಳಸಿಯನ್ನು ನಾವು ಪ್ರಾರ್ಥಿಸೋಣ. ಸರ್ವಜ್ಞಳಾಗಿರ್ತಕ್ಕಂಥವಳು, ಭಗವಂತನಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯಳಾಗಿರ್ತಕ್ಕಂಥವಳು. ತುಳಸಿಯ ಸ್ಪರ್ಶವನ್ನು ಮಾಡಿದರೆ ಸಾಕಂತೆ, ಸಕಲ ವಿಧವಾದಂತಹ ಪಾಪಗಳು ದೂರವಾಗುತ್ತದೆ. ಅಂತಹ ಆ ತುಳಸಿ ಭಗವಂತನಿಗೆ, ದಾಮೋದರ ನಾಮಕನಾದಂತಹ ಭಗವಂತನಿಗೆ ಅತ್ಯಂತ ಪ್ರಿಯಳಾದಂಥವಳು. ಅಷ್ಟೇ ಅಲ್ಲ, ದಾಸರು ತಿಳಿಸ್ತಾರೆ, ತುಳಸಿ ಇಲ್ಲದ ಪೂಜೆ ವಲ್ಲನೋ ಹರಿಗೊಳ್ಳನೋ. ಒಂದು ದಳ ಶ್ರೀ ತುಳಸಿ ಬಿಂದು ಗಂಗೋದಕವ ಇಂದಿರಾರಮಣ ನಿನಗೆ ಅರ್ಪಿತವೆನಲು. ಆ ಭಗವಂತನಿಗೆ ಒಂದು ದಳ ತುಳಸಿಯನ್ನು ಹಿಡಿದರೆ ಸಾಕಂತೆ. ಈಗಂತೂ ಅನೇಕ ಬುಟ್ಟಿಗಟ್ಟಲೆ ತುಳಸಿಯನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾ ಇದ್ದಾರೆ ಆ ಭಗವಂತನಿಗೆ, ಶ್ರೀರಾಮಚಂದ್ರನಿಗೆ, ಸೀತಾದೇವಿಗೆ ಹಾಗೂ ಲಕ್ಷ್ಮಣಸ್ವಾಮಿ ಹನುಮಂತ ದೇವರಿಗೆ ಮಾಡ್ತಾ ಇದ್ದರೆ. ಆದರೆ ಭಗವಂತನಿಗೆ ಒಂದು ದಳ ತುಳಸಿ ಇದ್ದರೆ ಸಾಕಂತೆ. ಆ ಒಂದು ದಳ ತುಳಸಿಯನ್ನು ಹಿಡಿದುಕೊಂಡು ಬಿಂದು ಗಂಗೋದಕವನ್ನು ಹಿಡಿದು ಕೃಷ್ಣಾರ್ಪಣಮಸ್ತು ಸ್ವಾಮಿ ಸಂತುಷ್ಟನಾಗು ಎಂಬುದಾಗಿ ಮನಸ್ಸಿನಿಂದ ಆ ಸ್ವಾಮಿಯನ್ನು ಪ್ರಾರ್ಥಿಸಿ ನಾವೇನಾದರೂ ಸಮರ್ಪಣೆ ಮಾಡಿದ್ದು ಅಂತಾದರೆ ತನ್ನ ಮಂದಿರದಲ್ಲಿ, ತನ್ನ ಅರಮನೆಯಲ್ಲಿ ಸಮಭಾಗವನ್ನು ಕೊಡ್ತಾನಂತೆ. ಅಂತಹ ಉದಾತ್ತವಾಗಿರ್ತಕ್ಕಂತಹ ಕರುಣಾಪೂರ್ಣನಾದಂತಹ ಆ ಸ್ವಾಮಿ ಶ್ರೀರಾಮಚಂದ್ರ. ಸಮಾಯಾತ ಸಮಾಯಾತ ಯೇ ಯೇ ಮೋಕ್ಷಪದೇಚ್ಛವಃ ಏವಂ ಆಘೋಷಯದ್ರಾಮೋ ದೂತೈರ್ ದಿಕ್ಷು ಸಮಸ್ತಶಃ. ಎಲ್ಲ ದಿಕ್ಕುಗಳಲ್ಲಿ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಕಳುಹಿಸಿ ಎಲ್ಲರ ಹತ್ರ ಹೇಳಿ ಕಳಿಸ್ತಾ ಇದ್ದಾರೆ, ನಾನು ಹೊರಡ್ತಾ ಇದ್ದೇನೆ ನನ್ನ ಲೋಕಕ್ಕೆ, ವೈಕುಂಠಕ್ಕೆ, ಯಾರಾದರೂ ಬರ್ತೀರೋ ಬನ್ನಿ ನನ್ನೊಟ್ಟಿಗೆ, ಎಲ್ಲರನ್ನ ಕರೆದುಕೊಂಡು ಹೋಗ್ತೇನೆ. ಸಮಾಯಾತ ಸಮಾಯಾತ ಯೇ ಯೇ ಮೋಕ್ಷ ಪದೇಚ್ಛವಃ, ಮೋಕ್ಷವನ್ನು ಯಾರು ಇಷ್ಟಪಡ್ತೀರೋ ಎಲ್ಲರೂ ಬನ್ನಿ ಎಂಬುದಾಗಿ ಕರೆದಿರ್ತಕ್ಕಂತಹದ್ದು. ಆ ಸಂದರ್ಭದಲ್ಲಿ ಅನೇಕ ಜನರು ಹೋಗಿದ್ದಾರೆ ಸ್ವಾಮಿಯೊಟ್ಟಿಗೆ. ಹೋಗದೆ ಉಳಿದಂತಹವರು ನಾವೆಲ್ಲರೂ ಕೂಡ. ಈಗ ಆ ಸ್ವಾಮಿ ಮತ್ತೆ ಕರೀತಾ ಇದ್ದಾನೆ, ಪುಷ್ಪ ಯಾಗವನ್ನು ನಡೆಸ್ತಾ ಇದ್ದಾರೆ, ಬನ್ನಿ, ಬಂದು ಭಕ್ತಿಯಿಂದ ನನಗೆ ಪುಷ್ಪಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ, ನಿಮ್ಮ ಮನಸ್ಸನ್ನತಕ್ಕಂತಹ ಪುಷ್ಪವನ್ನು ನನ್ನಲ್ಲಿ ಸಮರ್ಪಿಸಿ ವಿಶೇಷವಾದ ಫಲವನ್ನು ಪಡೆಯತಕ್ಕಂಥವರಾಗ್ತೀರಾ ಎಂಬುದಾಗಿ ಈ ವಿಶಿಷ್ಟವಾದ ಪುಷ್ಪ ಯಾಗ ಸಂದರ್ಭದಲ್ಲಿ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಸಂದೇಶವನ್ನು ನೀಡುತ್ತಾ ನಮ್ಮನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇದ್ದಾನೆ ಸೀತಾರಾಮ ಲಕ್ಷ್ಮಣಾಗ್ರಜ. ನಮ್ಮಲ್ಲಿ ವಿಶೇಷವಾದ ದಯೆಯುಳ್ಳಂಥವನಾಗಿದ್ದಾನೆ. ಅಂತಹ ದಯಾ ಸಮುದ್ರನನ್ನು, ದಯಾ ಸಾಗರನನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ಭಕ್ತಿಯಿಂದ ಅತ್ಯಂತ ಶ್ರದ್ಧೆಯಿಂದ ಪ್ರಾರ್ಥಿಸೋಣ. ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಉತ್ತಮವಾದಂತಹ ಜ್ಞಾನವನ್ನು ದಯಪಾಲಿಸು, ಭಕ್ತಿಯನ್ನು ನೀಡು, ವೈರಾಗ್ಯವನ್ನು ನೀಡಿ ನಮ್ಮನ್ನು ಅನುಗ್ರಹಿಸು. ಜ್ಞಾನ ಭಕ್ತಿ ವೈರಾಗ್ಯ ನಮ್ಮಲ್ಲಿ ವಿಶೇಷವಾಗಿ ಉಂಟಾಗಲಿ ಸ್ವಾಮಿ. ಲೌಕಿಕವಾದಂತಹ ವಿಚಾರಗಳಲ್ಲಿ ವೈರಾಗ್ಯ ಬರಲಿ, ಭಕ್ತಿ ನಿನ್ನ ಪಾದ ಕಮಲಗಳಲ್ಲಿ ಬರಲಿ, ಜ್ಞಾನ ನಿನಗೆ ಸಂಬಂಧಪಟ್ಟಿರ್ತಕ್ಕಂತಹದ್ದು ನಮಗೆ ಸ್ಪಷ್ಟವಾದಂತಹದ್ದು ಬರಲಿ ಎಂಬುದಾಗಿ ಜ್ಞಾನವನ್ನು, ಭಕ್ತಿಯನ್ನು, ವೈರಾಗ್ಯವನ್ನು ಪ್ರಾರ್ಥಿಸಿ ಆ ಜಗದೊಡೆಯನ ಕೃಪೆಗೆ ನಾವೆಲ್ಲರೂ ಕೂಡ ಪಾತ್ರರಾಗೋಣ. ಶ್ರೀರಾಮಚಂದ್ರ ರಾಮ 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 ಎಂಬುದಾಗಿ ನಾಮವನ್ನು ಉಚ್ಚರಿಸಿದರೆ ಸಾಕಂತೆ, ರಾ ಅನ್ನುವಂತಹ ಪದ ಉಚ್ಚರಿಸ್ತಾ ಇದ್ದಂತೆ ನಮ್ಮೊಳಗಡೆ ಅಸ್ಥಿಗಳಲ್ಲಿಯೂ ಕೂಡ ಅಡಗಿಕೊಂಡಿದ್ದರೆ ಪಾಪಗಳೆಲ್ಲವೂ ಕೂಡ ಹೊರಗಡೆ ಹೋಗಿಬಿಡ್ತದಂತೆ. ಆ ರಾ ಅನ್ನುವಂತಹ ಬೀಜಾಕ್ಷರವನ್ನು ಹೇಳ್ತಾ ಇದ್ದಂತೆ, ಮಾ ಎಂಬ ಬೀಜಾಕ್ಷರವನ್ನು ಹೇಳಿದ್ದು ಅಂತಾದರೆ ಹೊರಗಡೆ ಇರತಕ್ಕಂತಹ ಎಲ್ಲ ಪಾಪಗಳು ಯಾವುದೇ ಆದರೂ ಕೂಡ ಒಳಗಡೆ ಪ್ರವೇಶ ಮಾಡಲಿಕ್ಕಾಗದ ಹಾಗೆ ನಮ್ಮನ್ನು ಅದು ರಕ್ಷಿಸಿದಂತೆ ಮಾ ಅನ್ನತಕ್ಕಂತಹ ಬೀಜಾಕ್ಷರ. ಅಂತಹ ರಾಮ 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 ಅನ್ನುವಂತಹ ನಾಮವನ್ನು ಮೇಲಿಂದ ಮೇಲೆ ಉಚ್ಚರಿಸ್ತಾ ಇದ್ದರೆ ಎಲ್ಲ ಪಾಪಗಳಿಂದ ಮುಕ್ತರಾಗಿ ವಿಶಿಷ್ಟವಾದಂತಹ ಸ್ಥಾನಮಾನಗಳನ್ನು ನಾವು ಪಡೆಯತಕ್ಕಂಥವರಾಗ್ತೇವೆ. ಲೋಕದಲ್ಲಿ ಕೊನೆಗೆ ಸ್ವಾಮಿಯ ಸನ್ನಿಧಾನವನ್ನು ಸೇರಬಹುದು. ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಈ ದಿವ್ಯವಾದ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪರಮಂ ಪದಂ ಓಂ ನಾರಾಯಣಾಯ ವಿದ್ಮಹೇ ವಾಸುದೇವಾಯ ಧೀಮಹಿ ತನ್ನೋ ವಿಷ್ಣು ಪ್ರಚೋದಯಾತ್. ನಾರಾಯಣಾಯ ವಿದ್ಮಹೇ ವಾಸುದೇವಾಯ ಧೀಮಹಿ ತನ್ನೋ ವಿಷ್ಣು ಪ್ರಚೋದಯಾತ್. ಹಿರಣ್ಯವರ್ಣ ಹರಿಣೀಂ ಸುವರ್ಣ ರಜತಶ್ರಜಾಂ ಚಂದ್ರಾಂ ಹಿರಣ್ಮಯೀಂ ಲಕ್ಷ್ಮೀಂ ಜಾತವೇದೋ ಮಮಾವಹ ತಾಂ ಮಾವಹ ಜಾತವೇದೋ ಲಕ್ಷ್ಮೀಮನಪಗಾಮಿನೀ ಯಸ್ಯಾಂ ಹಿರಣ್ಯಂ ವಿಂದೇಯಂ ಕಾಮಸ್ಸಂ ಪುರುಷಾನಹೋ ಅಶ್ವಪೂರ್ವಾಂ ರಥಮಧ್ಯಾಂ ಹಸ್ತಿನಾದ ಪ್ರಬೋಧಿನಿ ಶ್ರೇಯಂ ದೇವೀಮುಪಹ್ವಯೇ ಶ್ರೀರ್ಮಾ ದೇವೀ ಜುಷಾಂ ಸೋಸ್ಮಿತಾಂ ಹಿರಣ್ಯ ಪ್ರಾಕಾರಮಾರ್ದ್ರಾಜ್ವಲಂತೀಂ ತೃಪ್ತಾಂ ತರ್ಪಯಂತೀಂ ಸ್ಥಿತಾಂ ಪದ್ಮವರ್ಣಾಂ ತಾಮಿಹ ಬಹ್ವಯೇ ಶ್ರಿಯೋ ಚಂದ್ರಾಂ ಪ್ರಭಾಸಾಂ ಯಶಸಾ ಜ್ವಲಂತೀಂ ಶ್ರಿಯಂ ಲೋಕೆ ದೇವಜುಷ್ಟಾಮುದಾರಾಂ ಪದ್ಮಿನೀ ಮೇ ಶರಣಮಹಂ ಪ್ರಪದ್ಯೆ ಲಕ್ಷ್ಮೀರ್ಮೇ ನಶ್ಯತಾಂ ತಾಂ ವೃಣೇ ಆದಿತ್ಯವರ್ಣೇ ತಪಸೋಧಿಜಾತೋ ವನಸ್ಪತಿಸ್ತವ ವೃಕ್ಷೋಧ ಬಿಲ್ವಃ ಅಸ್ಯ ಬಲಾನಿ ತಪಸಾನದಂತು ಮಾಯಾಂತರಾಯಾಸ್ಯ ವಾಕ್ಯ ಲಕ್ಷ್ಮೀ ಉಪೈತು ಮಾಂ ದೇವ ಸಖಃ ಕೀರ್ತಿ. विश्वासामलान्येष्ठामलक्ष्मीर्नाशयाम्यहं च सर्वान् निर्णत मे गृहान् द्वारान् दुराधर्षां नित्यपुष्टा करीषिणी ईश्वरी सर्वभूतानां त्वामिह भस्मये श्रियं मनसः काममाकोटिं वाचः सत्यमधीमहि नागुं रूपमन्यस्य मयश्रेयता यशः कर्धमेन प्रजा भूता मयि सम्भव कर्धमायं वातय मे कुले मातरं पद्ममालिनी आपसृजन्तु स्निग्धानि जिघ्रीतव समे गृहे देवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो मम वः आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मम वः मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रबोधङ्गावो दास्योऽस्मान् विन्देयं पुरुषानः प्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व श्रियै जातः श्रियानिर्याय श्रियं वयो जनितृभ्यो ददातु श्रियं वसाना अमृतत्वमायन् भवन्ति सत्यः सविधामि दद्योन श्रिय एवैनन्दच्छ्रियामा ददाति सन्ततमृचावषट्कृतं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। भूमिर्भूम्नाद्योर्वरिणान्तरिक्ष महित्वा उपस्थे देव्यतिथेऽग्निमन्नादमन्नाध्यायाददे आजङ्गो पृष्ठेन सदन्मातरं पुनः पितरं च प्रयं सुवः श्रद्धामविराजते वा पतङ्गाय शिष्यय प्रत्यस्य महद्भिः प्राणादमानत्यन्तश्चरति रोचना यक्षन्महिषः परावपमन्युना यदवर्त्या दीपयामसि मन्यपरास्य पृथिवीमनुदत्सते आदित्या विश्वेन देवावसरस्य समाभरन् देवे वसुन्धरा स्याद्वसुधा देवी आसवी श्रोत्रं चक्षुर्मनः देवी। गर्भिणी देवी प्रसोदरी सदने सत्यायने सीता पुत्रवती सावित्री अनो देवी मत्यङ्गी महोदरणी महोद्यतिष्ठत् शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रवती व्यापिनी सरसिज इह वायुमती जलशजनि सत्यन्धारा च सत्यन्धो परिमेधिनी परिधत्सङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखे देवीं नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। नीलां देवीं शरणमहं प्रपद्ये लक्ष्मीतरसे नमः। गृणाहि घृतवती सवितराधिपत्यै पयस्वतीरन्तिराजानोऽस्तु। ध्रुवादिशां विश्ववत्यघोरातेशानासहसो यामनोता बृहस्पतिर्मातरिस्तोतवायुस्सन्धुवानवाता अभिनो गृह्णन्तो विष्टम्भो दिवो धरणः पृथिव्या अस्येशाना जगतो विष्णुपत्नी विश्वौरचा इषजन्ति सुभूति शिवानो अस्मदिरुपस्थे विष्णुपत्नी च विद्महे श्रीभूतक्षी च धीमहि तन्नो नीला प्रचोदयात्। विष्णुपत्नी च विद्महे श्रीभूतक्षी च धीमहि तन्नो नीला प्रचोदयात्। भद्रं कर्णेभिः शृणुयामहे वाहं वसेम शबर्यजत्रा स्तुष्टुवागुदस्तनोभिः देवहितय्यनायो स्वस्ति न इन्द्रो वृद्धश्रवाः पोषा विश्वमेना स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। नमो ब्रह्मणे नमो अस्मग्नये नमः पृथिव्यै नमो ओषधीभ्यः नमो नमो वाचस्पतये नमो विष्णवे बृहते करोमि। ॐ शान्ति शान्ति शान्तिः। नमो वाचे या ज्योतिता या जागृतिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदेभ्यो मामृषयो मन्त्रकृतो मन्त्रपदय परादुर्वामुनीं मन्त्रकृतो मन्त्रपदीं परादां वैश्वदेवीं वाचमुद्यासगो शिवामदस्तां जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवे शर्म विश्वमिदं जगत् शर्म चन्द्र। चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भुवनं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मादहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे प्रजायै पशूनां भूयासमुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापान मृत्योर्मापातं प्राणापानो मामाहादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमनीं देवेभ्यो वाचमुख्याजगं दशोतेन्यां मनुष्येभ्यस्तं वा देवावन्तु शोभा पितरो न वदन्तु। ॐ शान्ति शान्ति शान्तिः। वातः पवतः मातरे सारण्यस्तवदोर्यः अहनिशं भवन्तु नस्य गुम्र ते प्रतिधीयता समशानाव्यच्छदसमादित्यमुदेतुनः शिवानश्चन्तमा भवतु सुमृडीक सरस्वती देव्यावसन्दृशे जीवात्मशिवात्मत्व आत्मन्तो भुजात्मवात्म अच्छित्वाक्यवास्तु भुजास्मान् विस्मः प्रतिष्ठावभूया स्वमा प्रतिष्ठाया चित्तस्य प्रतिष्ठस्य भूया वयं विस्मः गृहे मृतस्य निधर्हितः तदोलोधे जीवसे तदोलोधे भेषजो नमः आवाहवाद आवातु भेषजं शम्भोर्मयो भोर्नाहुरे प्रणायोगो सितारिषतो इन्द्रस्य गृहोऽसितन्व देवीरभिष्टया भवन्तु भीतये संयोरभिश्रवन्तु नः ईशानावार्याणां क्षयन्ते चर्गणेन याचामि भेषजं मित्राणापहोषधयः सन्तु दुर्मित्रा तस्मै भूय सूर्योऽस्मान् वेष्टियं च वयं धिष्मः आपोहिष्ठामयो भुवः तान ऊर्जे दधातन हेरणाय यक्षसे यो वः शिवतमोरसस्तस्य भाजय तेहनः यदेरिव मातरा तस्मारङ्गममभोयस्य क्षयाय जिन्वधा आपो जनयथा जनः मोदाम शरदः शतं भवाम शरदः शतगुं शृणवाम शरदः प्रब्रवाम शरदः शतमधीत स्याम शरदः शतं ज्योच्च सूर्यन्दृशे यवदगान्महतोर्णवात् विभ्राजमानस्य मध्य समावृषभो लोहिताक्षसूर्यो विभस्य मनसा मुणातो। ब्रह्मणश्चोदन्यसि ब्रह्मण आयेस्त्वा ब्रह्मण आपपनमसि धारितयं पृथिवी ब्रह्मणा महीधारितमेनेन महदन्तरिक्षं दिवस्ताधार पृथिवी देवाञ्जनहं वेद तदा धारयानि मावद्वेदो दिविस्वसदो मेधामनीषे माविशतागो समीचे भूतस्य मध्यव्यस्यावरुध्ये सर्वमाजुरजानि सर्वमाजुरजानि आभिर्गेर्भिर्यततो नमो नमः प्याययानि भो वर्धमा यदा स्तोतृभ्यो महि गोत्रारुचासि भूजिष्ठभाजो अधते स्यामा ब्रह्म प्रामानिष्पदन्नामासीत् शान्ति शान्ति यजुषा प्रजामायुद्धनञ्ज ॐ शान्ति शान्ति शान्तिः मित्रश्चं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्टरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु वक्तारमवतु अवतु मामवतु वक्तारो ॐ शान्तिः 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 तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः मानुषेभ्यः ऊर्ध्वं जिगातु भेषजो तन्नोऽस्तु चतुष्पदे ॐ शान्ति शान्ति शान्तिः सहना भवतु नो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ॐ। रामाय रामभद्राय रामचंद्राय वेधसे नाथाय रघुनाथाय सीतायाः ಪತಯೇ ನಮಃ. ಶ್ರೀರಾಮಚಂದ್ರನ ಅದ್ಭುತವಾದ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮ ಒಂಟಿಮಿಟ್ಟ ಎಂಬುದಾಗಿ ಹೆಸರನ್ನು ನಾವು ಕೇಳಿದ್ದೇವೆ. ಏಕಶಿಲಾನಗರ ಎಂಬುದಾಗಿ ಪುರಾಣಗಳಲ್ಲಿಯೂ ಕೂಡ ಕೇಳಿರ್ತೇವೆ. ಅಂತಹ ಕ್ಷೇತ್ರದಲ್ಲಿ ಸ್ವಾಮಿ ಸೀತಾ ಲಕ್ಷ್ಮಣ ಸಹಿತನಾಗಿ ಕೋದಂಡರಾಮಸ್ವಾಮಿ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ದರ್ಶನವನ್ನು ನೀಡ್ತಾ ಇದ್ದಾನೆ. ಅಂತಹ ಸ್ವಾಮಿಯ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮ ನಡೀತಾ ಇದೆ. 2.5 ಟನ್ಗಳಷ್ಟು ಪುಷ್ಪಗಳನ್ನು ಹಾಗೂ ಪತ್ರಗಳನ್ನು ಸಮರ್ಪಿಸ್ತಾ ಇದ್ದಾರೆ. ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಶೃಣ್ವಂತಿ ವಿಶ್ವೇ ಅಮೃತಸ್ಯ ಪುತ್ರ ಆಯೇ ಧಾಮಾನಿ ದಿವ್ಯಾನಿ ತಸ್ಥುಃ ಯಸ್ಯ ಪ್ರಯಾಣಮನ್ವನ್ಯಯುದ್ಧಿರ್ದೇವಾ ದೇವಸ್ಯ महिमानमर्चतः पार्थिवानि विममे स एतसो रजागुंसि देवः सविता महित्वना देवसविता प्रसवय ಬಂದಿದ್ದಾನೆ. ಹರೇ ಶ್ರೀನಿವಾಸ ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀರಾಮಚಂದ್ರನ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ 10 ವಿಧವಾದಂತಹ ಪುಷ್ಪಗಳನ್ನು, 6 ವಿಧವಾದಂತಹ ಪತ್ರಗಳನ್ನು ಸಂಪೂರ್ಣ ಸೇರಿಸಿದಾಗ 2.5 ಟನ್ಗಳಷ್ಟು ಆ ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಣೆ ಮಾಡಲಿಕ್ಕಾಗಿ ಎಲ್ಲ ಸಿದ್ಧತೆಯನ್ನು ಮಾಡಿರ್ತಕ್ಕಂತಹದ್ದು. ಇಂತಹ ಸಂದರ್ಭದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ಈ ಪುಷ್ಪಾರ್ಚನೆ ನಡೀತಾ ಇದ್ದರೆ ವೀಕ್ಷಿಸಿ ಧನ್ಯರಾಗ್ತಾ ಇದ್ದೇವೆ. ಇಂತಹ ಭಾಗ್ಯವನ್ನು ಜಗದೊಡೆಯ ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಟ್ಟಿರ್ತಕ್ಕಂತಹದ್ದು. ಈ ಭಾಗ್ಯ ಸರ್ವದಾ ನಮ್ಮೆಲ್ಲರ ಮೇಲಿರಲಿ ಎಂಬುದಾಗಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸ್ವಾಮಿಯಲ್ಲಿ ಸಮರ್ಪಿಸೋಣ. ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸುತ್ತಾ ಈ ಅರ್ಚನೆ ಅನ್ನತಕ್ಕಂತಹದ್ದು ಬಹಳ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ನಮ್ಮ ಮನಸ್ಸಿಗೆ ಮುದವನ್ನು ನೀಡುವಂತಹದ್ದಾಗ್ತಾ ಇದೆ. ಋಗ್ವೇದ, ಯಜುರ್ವೇದ, ಸಾಮವೇದ, ಅಥರ್ವ ವೇದಗಳನ್ನು ಭಕ್ತಿಯಿಂದ, ಶ್ರದ್ಧೆಯಿಂದ ಸಸ್ವರವಾಗಿ ವೇದ ಪಂಡಿತರು ಪಠಿಸ್ತಾ ಇದ್ದಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳನ್ನು ಕೇಳುತ್ತಾ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಈ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯರಾಗೋಣ, ಧನ್ಯ ಜೀವಿಗಳಾಗೋಣ. ಇದೊಂದು ಅದ್ಭುತವಾಗಿರ್ತಕ್ಕಂತಹ ಅವಕಾಶ. ಸ್ವಾಮಿ ನಮ್ಮೆಲ್ಲರನ್ನು ಕೂಡ ಈ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಭಾಗಿಗಳನ್ನಾಗಿ ಮಾಡ್ತಾ ಇರತಕ್ಕಂತಹದ್ದು. ಪತ್ರಂ ಪುಷ್ಪಂ ಫಲಂ ತೋಯಂ ಯೋ ಮೇ ಭಕ್ತ್ಯಾ ಪ್ರಯಚ್ಛತಿ. ಭಕ್ತಿಯಿಂದ ಏನನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತೇವೋ ಅದೆಲ್ಲವನ್ನು ಕೂಡ ಸ್ವಾಮಿ ಸ್ವೀಕಾರ ಮಾಡಿ ನಮ್ಮನ್ನು ಅನುಗ್ರಹಿಸುತ್ತಾನೆ. ಆದ್ದರಿಂದ ಭಕ್ತ್ಯಾ ತುಷ್ಯತಿ ಮಾಧವ. ಭಕ್ತಿ ಬಹಳ ಮುಖ್ಯ. ಭಕ್ತಿ ಇಲ್ಲದ ಹಾಗೆ ಏನು ಮಾಡಿದರೂ ಕೂಡ ಅದು ವ್ಯರ್ಥ ಅಂತ ಹೇಳ್ತಾರೆ. ಆದ್ದರಿಂದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಭಕ್ತಿಯಿಂದಲೇ ಆ ಸ್ವಾಮಿಯನ್ನು ನಾವು ಶರಣು ಹೊಂದಬೇಕು. ಭಕ್ತಿ ಇಲ್ಲದ ಹಾಗೆ ಏನು ಮಾಡಿದರೂ ಕೂಡ ಅದು ವ್ಯರ್ಥ. ಆ ಸ್ವಾಮಿಯಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಶ್ರದ್ಧೆಯಿಂದ ಸಾಧನೆಯನ್ನು ಮಾಡಿ ಪ್ರಾರ್ಥನೆಯನ್ನು ಸಲ್ಲಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ಸೀತಾಪತೆ ಶ್ರೀರಾಮಚಂದ್ರ ಲಕ್ಷ್ಮಣಾಗ್ರಜ ರಕ್ಷಮಾಂ ರಕ್ಷ ಪಾಹಿ ಮಾಂ ಪಾಹಿ ಆಪದಾಂ ಅಪಹರ್ತಾರಂ ದಾತಾರಂ ಸರ್ವಸಂಪದಾಂ ಲೋಕಾಭಿರಾಮಂ ಶ್ರೀರಾಮಂ ಭೂಯೋ ಭೂಯೋ ನಮಾಮ್ಯಹಂ ಎಂಬುದಾಗಿ ವಿಧ ವಿಧವಾಗಿ ಆ ಸ್ವಾಮಿಯನ್ನು ನಮಸ್ಕರಿಸೋಣ. ಸ್ವಾಮಿಗೆ ವಿವಿಧ ಪುಷ್ಪಗಳನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾ ಇದ್ದಾರೆ. ಪುಷ್ಪಗಳ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡುವುದರ ಮುಖಾಂತರ ಸ್ವಾಮಿಗೆ ನಾವೆಲ್ಲರೂ ಕೂಡ ಸಮೀಪವಾಗ್ತಾ ಇದ್ದೇವೆ. ಸ್ವಾಮಿಯೂ ಕೂಡ ನಮ್ಮೆಲ್ಲರ ಮೇಲೆ ತನ್ನ ಕರುಣಾಪೂರ್ಣವಾದಂತಹ ದೃಷ್ಟಿಯನ್ನು ಬೀರ್ತಾ ಇರುವಂತಹದ್ದನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಇಂತಹ ಭಾಗ್ಯ ಸರ್ವದಾ ನಮ್ಮದಾಗಿರಲಿ. ಸ್ವಾಮಿ ಶ್ರೀರಾಮಚಂದ್ರ ಪ್ರಭೋ, ಇಂತಹ ಭಾಗ್ಯವನ್ನು ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಮೇಲಿಂದ ಮೇಲೆ ನೀಡ್ತಾ ಇರು, ನಮ್ಮನ್ನು ಅನುಗ್ರಹಿಸ್ತಾ ಇರು ಎಂಬುದಾಗಿ ನಾವು ಪ್ರಾರ್ಥಿಸೋಣ. ಕಡಪ ಜಿಲ್ಲೆ, ಆಂಧ್ರ ಪ್ರದೇಶದ ಕಡಪ ಜಿಲ್ಲೆಯ ಒಂಟಿಮೆಟ್ಟು ಎಂಬುದಾಗಿ ಈ ಕ್ಷೇತ್ರದ ಹೆಸರು. ಇಲ್ಲಿಯೇ ಅತ್ಯಂತ ಪ್ರಸಿದ್ಧವಾಗಿರ್ತಕ್ಕಂತಹ ಪೋತನ ಅಮಾತ್ಯರು ಸ್ವಾಮಿಯ ಸೇವೆಯನ್ನು ಮಾಡಿ ರಾಮಚಂದ್ರನ ಅನುಗ್ರಹವನ್ನು ಪಡೆದು ಭಾಗವತವನ್ನು ಬರೆದಿರ್ತಕ್ಕಂಥವರು ತೆಲುಗಿನಲ್ಲಿ. ಅಂತಹ ಆ ಭಾಗವತ ಪೋತನ ಭಾಗವತ ಎಂಬುದಾಗಿ ಪ್ರಸಿದ್ಧಿಯನ್ನು ಪಡೆದಿರತಕ್ಕಂತಹ ಆ ಭಾಗವತದ ರಚನೆಗೆ ಮೂಲ ಸ್ಥಾನ ಈ ಒಂಟಿಮೆಟ್ಟ ಅನ್ನತಕ್ಕಂತಹದ್ದು. ಇಂತಹ ಪುರಾಣ ಪ್ರಸಿದ್ಧವಾದಂತಹ ಅತ್ಯಂತ ಜ್ಞಾನ ನಿಧಿಯಾಗಿರ್ತಕ್ಕಂತಹ ಶ್ರೀರಾಮಚಂದ್ರನ ಜಾಗರೂಕವಾಗಿರ್ತಕ್ಕಂತಹ ಮೂರ್ತಿ ಸನ್ನಿಧಾನ ಈ ಕ್ಷೇತ್ರದಲ್ಲಿರುವಂತಹದ್ದಾಗಿದೆ. ಅನೇಕರಿಗೆ ಅನೇಕ ವಿಧವಾಗಿರ್ತಕ್ಕಂತಹ ಜ್ಞಾನಧಾರೆ ಇಲ್ಲಿ ಪಡೆದಿರ್ತಕ್ಕಂತಹದ್ದು, ಬಂದಿರತಕ್ಕಂತಹದ್ದು, ಒದಗಿರ್ತಕ್ಕಂತಹದ್ದು ಸ್ವಾಮಿಯ ಅನುಗ್ರಹದಿಂದ ನಾವು ಅದನ್ನು ಕೇಳಬಹುದು, ತಿಳಿದುಕೊಳ್ಳಬಹುದು. ಈ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಕ್ಷೇತ್ರದಲ್ಲಿರುವ ಗೋಪುರಗಳು ಇವೆಲ್ಲವನ್ನು ಕೂಡ ವೀಕ್ಷಿಸುತ್ತಾ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಈ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮವನ್ನು ವೀಕ್ಷಿಸಿ ಕೃತಕೃತ್ಯರಾಗೋಣ. ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ರಾಮಾಯ ರಾಮಭದ್ರಾಯ ರಾಮಚಂದ್ರಾಯ ವೇಧಸೇ ನಾಥಾಯ ರಘುನಾಥಾಯ ಸೀತಾಯಾಃ ಪತಯೇ ನಮಃ. ಸೀತಾಪತಿ ಶ್ರೀರಾಮಚಂದ್ರ ಪ್ರಭೋ ರಕ್ಷ ಮಾಂ ರಕ್ಷ. ನಮೋ ನಮೋ ನಾಥ ನಮೋ ನಮಸ್ತೆ, ನಮೋ ನಮೋ ರಾಮ ನಮೋ ನಮಸ್ತೆ. ಪುನಃ ಪುನಸ್ತೆ ಚರಣಾರವಿಂದಂ ನಮಾಮಿ ನಾಥೇತಿ ನಮನ್ಸರೇಮೆ. रक्षसा मनसा तज्जुषस्व हर्यस्त्रे स्वयद्वर्ण अग्निर्नाभिर्मृषे तनुः। वा जरोषाणः वाजपतेः कविरग्निर्हव्याण्यक्रमे ददात्तानि दाशुषे हरित्वाग्ने पुरं भजं विप्रगं सहस्य धीमहि दृशद्वर्णं दिवे दिवे भेत्तारो भङ्गुरावतः त्वमग्ने द्विभिस्त्वमासु सुक्षणिस्त्वमध्यस्त्वमश्वनस्परि तं वनेभ्यस्तमोषधीभ्यस्तनुना रुपते जायते शुचिः देवस्य त्वा सवितुः प्रसवेऽस्मिनोर्बाहुभ्याम् ओष्णाहस्ताभ्याम् पृथिव्याः सधस्थेज्ञ पुरीष्यमङ्गिरस्वत्खनामि ज्योतिष्वन्तं त्वाग्ने सुप्रतीकमजस्रेण भानुनादीज्यानो प्रजाभ्यो हितं सन्तं पृथिव्या सधस्थेज्ञं परेष्यमङ्गिरस्वत्खनामि अपां पृष्ठमधि सप्रथा उर्वग्निं भरिष्यदपरामविष्णो वर्धमानं महा पुष्करं देवो मात्रया वरुणा प्रथस्वा कर्म च स्थो वर्म च स्थो अच्छित्रे बहुले बुभे यजस्पति संवसाथां भर्तमग्निं वरेष्यम् संवसाथागुं सुवर्विता समीचे पुरुषात्मना अग्निमन्तर्भरिष्यन्ते ज्योतिष्मन्तमजस्रवितो ज्योतिविश्वभराः सर्वात्मा प्रथमो निरमन्थदग्ने त्वामग्ने पुष्कराद्यथर्व निरमन्थता विश्वस्य वाघतः त्वमुत्वा दद्यङ्गुषिः पुत्र ईधे अथर्वणः पुत्रहणं पुरन्दरं त्वमुत्वा पाथ्यो वुषा समीधे दस्युहन्तमो जय रणे रणे सीतः तस्य पुलोके चिकित्स्वा साधया यज्ञगुं सुकृतस्य यो नो देवावीर्देवान् हविषाय जास्यज्ञे बृहद्यजमाने स्वयोधा होता होतु सदने विदान शेषोऽतिदिवागुं वसदत्सुदक्षः सहस्रं भरः सुजिह्वा अग्निः सगुंसेनस्त्वमागुं वसितोजस्व देववीतमः जनिष्याहि अग्रे अह्नागो हितो हिते स्वर्गो वनेषु मे सप्तरत्ना दधानोऽग्निर्होता सन्ते वायुर्मातरिस्वा दधातु तानायै हृदयं यद्विलिष्ट यश्चरति प्राणभेद तस्मै च देवि वषडस्तदुभ्यम् सुजातो ज्योतिषा सह सर्मवरोधना सदस्वाहा आसो अग्ने विश्वरूपं संयजस्व विभावसो उदशिष्टस्तद्भरामानो देव्या कृपा च भासा बृहता सुशुक्वनिराज्ञेयाहि सुषष्टिभिः ऊर्ध्वभूषणभूतये तिष्ठा देवो न सविता ऊर्ध्ववाजस्य सनिता जनञ्जिभिर्वाघद्भिर्विह्वयामहे जातो गर्भो अशिरोदस्योरग्ने कारं विभृतवोषधीषु यत्रस्य परितमावद्यक्रमातृभ्यो अधिकनिक्रदत्या पुरोपमीड्वङ्ग आसुर्भव आद्यर्वल् भव प्रजाभ्य मानुषेभ्यः समङ्गिरः वा पृथिवी अभिशोषुतो मान्तरिक्षं मा वनस्पतीनु वादे कनिक्रदन्नानदत्रासमपत्वा अग्न्यं वरेष्यं वा। वृषभो वा कलित्यदत्सुयुक्तो वृषणा रथे वृषाग्निं वृषणं भरन्नवाङ्गर्भगो समुद्रियो ओषधय प्रतिगृह्णयिताग्निमेतगुं शिवमा यन्त्रमभ्यत्र युष्मान् ओषधय प्रतिमोधत्वमेनं पुष्पावती सुपिप्पलाः अयं वो गर्भरुत्वयः रत्नगं दधस्थमासदतु विवाजसा पृथुना शोषसा नो बाधस्तद्विषो रक्षसो अमीवाः कर्मणा बृहतर्मणिस्यामज्ञरहं सहवस्य प्रणीतौ आपो हि स्थामयो भवस्तान ऊर्जे दधातना हेरणाय चक्षसे यो वः रसस्तस्य भाजयते अलः शरीरिव मातरः आत्मा अरङ्गमामभोयस्य क्षयाय जिन्वता आपो जन यथा जनः मित्रस्तगुंसुज्य पृथिवीं भूमिं च ज्योतिषा सह जातं जातवेदसमज्ञौ वैश्वानरं विभो यक्ष्माय त्वा सगुं सृजामि प्रजाभ्यः त्वा देवा वैश्वानराः सगुं सृजन्त्वानुष्टुभेन छन्दसाङ्गिरस्मत् रुद्राः सम्भृत्य पृथिवीं बृहज्ज्योतिः तेषां भानुरजस्र इच्छुक्रो देवेषु रोचते सगं सृष्टां वसुभिरुद्वैधीरैः कर्मण्यामृतम् हस्ताभ्यां मृद्वीं कृत्वासि देवालीकरोतु ताम् देवाली सुखबर्धा सुकरीरा सौपसा तुभ्यमदिते मह ओघान् दधातु हस्तयोः सुखां करोतु शक्त्या बाहुभ्यामदितिर्धिया माता पुत्रं यथोपस्थे साग्निं बिभर्तु गर्भः मुखस्य शिरोसि यज्ञस्य पदेस्तः भवस्वा गृह्णन्तगायत्रेण छन्दसाङ्गे रस्पत्रसंयसि रुद्रास्वादृन्वैष्णभेन छन्दसाङ्गे रस्तमन्तरिक्षमस्यादित्यास्वा शृण्वन्तु जागतेन छन्दसा देवा वैश्वानरा आकृण्वन्तानुच्यते छन्दसाङ्गिरस्वत्सिखो ध्रुवासि धारयामय प्रजागुं आयस्तोधं गोपत्यगुं सुवीर्यगुं प्रजातान् यजमाना आदित्येरास्तास्तितिस्थिरं गृह्णादिवाङ्केन छन्दसाङ्गिरस्वतो कृत्वा यथा मे मुख मन्मययोनिमग्नये पुत्रेभ्यः सम्प्रयच्छदतिसभयानिति अथवस्ताधूपयं तु गायत्रेण छन्दसाङ्गिरस्वद्रुद्रास्वा धूपयं तु वैष्णवेन छन्दसाङ्गिरस्वदादित्यास्वा धूपयं तु जगेन छन्दसाङ्गिरस्वद्विश्वे स्वा देवा वै वानराधूपयं त्वानुष्टुभेन छन्दसाङ्गिरस्वदिन्द्रस्वा धूपयत्सङ्गिरस्वद्विष्णस्वा वरुणस्वा धूपयत् देवी विस्तरे तावते पृथिव्या हस्तेऽङ्गिरस्वत्खनत्करणानां विस्तरे व्यावते पृथिव्या हस्तेऽङ्गिरस्वत्तदुःखे सा देवी विस्तरे व्यावते पृथिव्या तदस्तेऽङ्गिरस्वदवीन्द्र मुखे ज्ञाता देवी। विस्तरे यावते पृथिव्या तस्ते त्रयो जनयस्व वीर्विस्तरे यावते पृथिव्या सदस्ते रक्तपदं एतां ते परिदधामि भित्ते श्रवसा पृथिवी सत्यं चित्रस्य वस्तमो पृथिव्या ध्रुवात्तो पदवस्ताच्छन्दन्तु गायत्रेण जलाङ्गिरस्तात् रुद्रास्त्वाच्छन्दन्तो दैष्टवेन छन्दसाङ्गिरस्वरादित्या स्वाच्छन्दन्तो जागतेन छन्दसाङ्गिरस्त्वद्विश्वे त्वा देवा वैश्वानराच्छन्दारष्टवेन छन्दसाङ्गिरस्त्वतो समास्ताग्ननुतमवर्धयन्तु संवत्सरार्षयो यानि सन्दिव्येन दीदिरोचनेन विश्वा आभाहि प्रदिश पृथिव्या ह्यस्वाग्ने प्रचबोधयेन मुच्यतिष्ठमहते सौभगाय माचरतुपदत्ताते अग्ने ब्रह्माणस्ते यशसस्तन्तु मान्ये वामग्ने वृणते ब्राह्मणा इमे शिवो अग्ने संवरणे भवानः नो अभिमाति जिच्छस्वे गये जागृह्य प्रयुच्छन् एवाग्ने अधिदारजारयं मात्वा निक्रम पूर्वचितो निकारिणः क्षत्रमग्ने सुजममस्तु तुभ्यमुपसत्तावर्धतान्ते अनिष्कृतः क्षेत्रेणाग्ने स्वायस्वगुम्रभस्वमित्रे नाग्ने मित्रधेय यतस्वा जातानां मध्यमस्था एधिराज्ञामग्ने विहव्यादिदिहिः अतिनिहो अतिसिधात्यजित्यमत्यरातिमग्ने स्वाह्यग्ने दुरिता सहस्वाथास्मभ्यगो सह वीरागो रजन्दाः दृश्यो जातवेतानिष्ठतो विराडग्ने क्षत्रवद्दिदिह आशाः प्रमुञ्चन्मानुषीरियं शिवाभिरद्य परिपाहिना वृधे सहस्पदे सवितर्बोधये नगुंसगुंसित चिच्छन्तरागुंसगुंसिषादि वर्धयै नमो महते सौभगाय विश्वकेन मनुमदन्तु देवाः प्रभो याजदयद्यमत्रबृहस्पद अभिदस्ते रमुञ्जः योहतामश्विना मृत्युमस्मात् देवानामग्नेभिषजासिचीभिः उत्वयं तमसस्पर्यवश्यन्तो ज्योतिरुत्तरम् एवं देवत्यासौर्यमगन्मज्योतिरुत्तमम् ऊर्ध्वास्य समिधो भुञ्चूर्ध्वा शुक्रा सोतिगश्चग्नेः तनो विश्ववेदा देवो देवेषु देवः नक्तिमध्वा घृतेन मध्वा यज्ञं नक्षते प्रीणानो नरा सगंसोऽग्ने देवस्वभिता विश्ववारः अक्षाय मे दशवसा घृतेनेदानो पर्ण्यन्नमसा निर्गस्रजा अध्वरेषु प्रयत्सु प्रयच्छनस्य महिमानमग्ने स्वैमन्द्रास प्रयसः वसुधातमश्च वारो देवीरन्वस्य विश्वे प्रदादन्ते अग्ने व्यजसोधाम्ना पद्यमानाः ते अस्य योषणे दिव्येन योषा उषाचानत्वा यज्ञमवतामध्वरन्नः देया विष्टामभिगृणीत विश्वो देवीर्बलिर्सदं सरस्वती भारती कर्णस्तरेवमद्भुतं सुवीरम् वनस्पदेव सुजाननानस्पना देवेशो अग्ने स्वाहा गृणीयातवेद इन्द्राय हव्या गर्भस्तमभक्तनाग्रे भूतस्य जातः पदरेक आसीत्। प्राणतो निमिषतो महित्वेक इत्राजा जगतो बभूव ईशे अस्य त्वपदस्य तस्पदः तस्मै देवाय हविषा विधेम। या तदा बलदायस्य विश्वमुपासते यजतयस्य देवाः यथायामृतयस्य मृत्युः तस्मै देवाय हविषा विधेम। यस्य मे हिममन्तो महित्वा यस्य समुद्रगुरसया साहुः यस्य माः प्रदिशो यस्य बाहु कस्मै देवाय हविषा विधेम। यं क्रन्दसि अवतादस्य भाने अद्धि चेतां मनसा रेजमाने यत्राधिसूर उदितौ व्येति कस्मै देवाय हविषा विधेम। यो नद्यो रुक्रा पृथिवी च दृढे येन सुवस्तभितं येन नागा अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। आपो यन्महति विश्वमायं दक्ष तथा जनयन्तीरग्निं देवानां निरवर्तता सुरेकः तस्मै देवाय हविषा विधेम। यच्चिदापो महिना पर्यवस्यं दक्ष ददाना जनयन्तीरग्निं देवेष्वधिदेवयेकासीत् कस्मै देवाय हविषा विधेम। समन्यायञ्जुपजञ्जन्यास्तमानमोर्वन्नद्यः प्रणन्ते तमशुचिगुं शुचज्योति दिवागुं समपान्नपातं परितस्थुरापः हिरण्यवर्णस्स हिरण्यसन्दृगपा नपात्सेतु हिरण्यवर्णः हिरण्यजात्पर्योने एर्निषद्य हिरण्यदादधत्यन्नमस्मै हिरण्यवर्णासु जजः पावकायासु जात तस्य भोजास्मिन्द्रः अग्निया गर्भं दधिरे विरूपास्ताना आवश्यगुस्यो न भवन्तो यासागुं राजा वरुणो जातिमध्ये सत्यानृते अवपश्यञ्जनानां मधुस्तु च जोजाः पावका तान आपश्यद्गुस्यो न भवन्तो यासां देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं वजसोन्दन्ति शुक्रा ताना आपश्यगुस्यो न भवन्तो यासां देवादिवि कृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं वजसोन्दन्ति शुक्रा ताना आपश्यगुस्यो न भवन्तो शिवेन मा चक्षुषा पश्यतावः शिवजा अन्वो वस्पृततत्त्वजं मे सर्वम् अग्नेगं रक्षुषदोः वेमयवच्च बलमोजो निधत्ता यदतः सम्व्रजतीरः अन्वदन्ताः ते तस्मादानद्यो ओ नामस्तथा वो नामानि सिन्धवः सम्प्रस्युता वरुणेन जङ्घीवगुं समवल्गताम्। तदा आप्नोदिन्द्रवोदिति तस्मादापो अनुष्ठना अपकामगुस्यन्दमाना अभिवरत ओहिगं मा इन्द्रवश्शक्तिभिर्देवीस्तस्मात् आत्वात्कामवोहितम् एको वो देवोऽप्यत्यतिष्ठत्यन्दमाना यथा वशम् उदानिशर्महीरिति तस्मादुदकमुच्यते आदित्पश्यां नितवाशुनोम्यामाघोष गच्छति वान्वासाम् तीव्रोलसामधुभृतामरङ्गमाम प्राणेन सह वत्ससागन् आपो देवीर्घृतमिन्वा ऊ आपो अग्निसोमो बिभ्रत्यापा इत्ताः मन्ये भेजानो अमृतस्य तरेरण्यवर्णा अतृपञ्यदावः आपो हिष्ठेति तिस्रः दिविश्वजस्मान्तरिक्षे जतस्मात् पृथिव्यास्तम्भवभ्राजं गच्छा तपोजो निरसि विश्वाभिस्मादिभिरच्छिद्रा नुतदधां नृतं योनिः सत्यं योनिर्ब्रह्म योनिः क्षत्रं योनिर्ब्रह्म योनिः क्षत्रं योनिः पृथिवी योनिरन्तरिक्षं योनिर्द्यौर्योनिर्दिशो योनिः पृथिव्या प्राणादपानगुं सन्दन्वपाना ध्यानगुं सन्दनं ध्यानाच्चक्षुस्सन्दन श्रोत्रगुं सन्दन श्रोत्रात् पृथिवीगुं सन्दन पृथिव्या अन्तरिक्षगुं सन्दन्वन्तरिक्षा दिवमनो विक्रमस्मदनो प्राणादपानगुं सन्दन्वपाना ध्यानगुं सन्दन ध्यानाच्चक्षुस्सन्दन चक्षुषश्रोत्रगुं सन्दन श्रोत्रात् पृथिवीगुं सन्दन पृथिव्या अन्तरिक्षगुं सन्दन्वन्तरिक्षाद्दिवमनो स्वर्गं लोकमनुसन्दन ऋचात्मा छन्दसा साधयामि असत्कारेण त्वा छन्दसा साधयामि हिङ्गारेण त्वा छन्दसा साधयामि प्रस्तावेन त्वा छन्दसा साधयामि उद्गीतेन त्वा छन्दसा साधयामि प्रतिहारेण त्वा छन्दसा साधयामि स्फुटेन त्वा छन्दसा साधयामि निधनेन त्वा छन्दसा साधयामि भूतं वो विश्ववेदसगं हव्यवाह समत्यं यजिष्ठवृञ्जसे गिरा अगन्म महानभसाय विसंयोदीदाय समिद्धस्वेदुरोणे चित्रभानुगुं रोदसी अन्तरुर्वे स्वाहुतं विश्वतः प्रत्यञ्जं मा अजमिह धन्वे वाजते मनुबोध ब्रह्माणि वेरुतत परिविश्वानि काव्यानि मे चक्रमिवा भुवत ओभेषुश्चन्द्रविस्पदे दर्वे श्रीनिश आसने उतो ना उत्पपूर्जा उक्तेषु तव तत्पदा स्तोतृभ्या आभरा इन्द्रादधीता अत्तभर्वृत्तान् यप्रतिष्ठितः यघाननवतीर्धवा अत्राह घोरमन्वतनामत्वक्षुर ईच्यं मा इत्था चन्द्रमृगा गृहे इच्छन्नस्मस्य जक्षिरः पर्वते स्ववश्रितम् अविन्दच्छर्जनावति इन्द्रमिद्यातिनो बृहदिन्द्रमर्केभिरश्विनः इन्द्रं वाणीरणोषता इन्द्रो दीर्घाजचक्षसा आसूर्जगुं रोहजद्दिवि अपकामगुस्यन्दमाना अभिवर्तवोहिकं इन्द्रावश्यक्तिभर्देवी तस्मात् आत्मात्मामवोहितम् एको वो देवो अप्यतिष्ठच्छिन्दमान यथा वशम् उदानि शर्महेरिति तस्मादुदकमुच्यते आदित्पश्यां युतवा शृणोम्याम घोषो गच्छति वान् वासाम् तीव्रोरसामधुभृतामरङ्गमाम प्राणेन सह वत्ससागन् आपो देवीर्घृतमिन्वाहु आपो अग्निशोमो बिभ्रत्याप इत्ताः मन्ये भेजानो अमृतस्य तर्हिरण्यवर्णा अतृपञ्जदावः आपो हिष्ठेति तिस्रः दिविश्वजस्मान्तरिक्षे इन्द्राजद्धर्योश्च सम्मिश्ला आवजोजुजा इन्द्रादधीजा अत्तभिर्वृत्तान् यप्रतिस्तुतः यघाननवतीर्धवा अत्राह घोरमन्वतनामत्वष्टुर ईक्ष्यं मा इत्था चन्द्रमसो गृहे इच्छन्नश्वश्च यच्छिरः पर्वते स्ववश्रितम् अविन्दच्छर्जनावते इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रं वाणीरणूषता इन्द्रो दीर्घाजचक्षसा आदूर्जगं रोहजद्दिवि गोभिरत्रिमैरजत इन्द्रायिद्भर्योस्तजासंमिश्रा आवजोजुजा इन्द्रो वज्रीहिरण्यजः इन्द्रवाजे शृणोवसहस्रप्रधने सुजा उग्र उग्राभिरोतिभिः तमिन्द्रं वाजजामसि महे वृत्राय हन्तवे सवृषा वृषभो भुवत इन्द्रश्च दामने घुट आदिष्ठ सबले हितः युम्नी श्लोकी स सौम्यः गिरावज्रो न सम्भृतः सबलो अनपत्सुतः समक्ष उग्रो अस्तुतः अजमग्निसहस्रिणोऽग्निर्मूर्धा स्वामग्ने पुष्करादधि अबोध्यग्निः समिधा जनानां चतुर्धेनिमिबाधते मुषासं यक्वा इव प्रवजामुच्यहान प्रभानवशिष्टतेनाकमच्छा अवोचामकवजे मेध्यायवज वन्दार्वृषभाय वृष्णे गविक्षिरो नमसा स्तोममग्नो दिवीव रुक्ममुरुव्यञ्जमश्रेद अबोधिहोता जयथा देव ऊर्ध्वा अग्निः सुमना प्रातरस्थात् समिद्धस्य ऋषदर्षि पाजो महन् देवस्तमसो निरमोचि जनस्य गोपा अजनिष्ठजागृभे निदक्षस्सुभिता जनव्यसे घृतप्रतीको बृहतादिविस्पृशा आद्यमद्विभाति भरतेभ्यः पामग्ने अङ्गिरसो गुहाहितमन्भविन्द शिष्यजानं वने वने स जाजसे मध्यमानः महत्त्वामाहुस्सहसस्तुभ्यमङ्गिरः तुभ्येदमग्ने मधुमत्तमं वनस्तुभ्यं मनीषायमत्तशकुं हुते पाङ्गिरश्चिन्धिमिवावनि ईर्महीरा प्रणन्ति शवसा पद्भजन्ति च शकुं समिद्युवसे वृषन्नग्ने विश्वा कान्यर्जा इडस्पदे समिध्यसे स नो वसून्याभरा अग्निं वः पूर्जङ्गिरा देवमीडे वसूनां समर्यवः पुरप्रियं मित्रुन्नक्षे एतसाधसं त्वाञ्चित्रश्रवस्तमावन्दे भिक्षु जन्तवः शोचिष्केशं पुरप्रियाख्ये अब्जायवोढवे आते अग्नजिधीमहि द्युमन्तं देवाचरं मा यद्धस्याते पनीयसि समिद्धीतजति जवीषग्रस्तोतृभ्या आभरा अस्ता अशान्तो भिक्षुजन्तवः शोचिष्केशं पुरुप्रियाग्ने हव्याजवोढवे आते अग्निजिधीमहि द्युमन्तं देवाचरं मा यद्धस्याते पनीयसि समिद्धीतजति। जवीषग्स्तोतृभ्या आभरा अक्तिन्तं मन्ये जवसरस्तञ्जन्ते धेनवः समर्वन्त आशवो ओस्तन्नित्यासो वाजिना इषग्स्तोतृभ्या आभरा चो अग्निर्जावसर्गुणे संयमाजन्ते धेनवः समर्वन्तारघध्रुवस्तु जातासः सगुं सुजातासः सूरजा इषग्स्तोतृभ्या आभरा। ॐ प्रियं दसा सुदक्षास्या रहोषिणः इन्दोराजिन्द्राः प्रापाशाधीरा सोदक्षस्य प्रहोषिणा इन्दौ हौ वाजी आदिन्द्रो यवाशावीराः ऐ मेधा इन्द्रो या। ओम ओ वा ऋतो महिरापा ओम ओ वा वृषा वृषा यतेन्द्रो अनजभृताः महिरापा महिरापा वर्षन्ताः तत्रा पूषा पूषा वा दासुषे गौर्धजाहाजी तिमरुताहं श्रवास्योर्मा तामाघोनां युक्तावान्हदिः रथाः नावेदसे वऊपा गौर्दयति मरुताः मे श्रवस्तिर्मा कामगोणाम् ऊहुबाज युक्तावान्हाजिः राधा नावेदासे ओहो भा ओहोति ना उपनो हरिभिस्तुतो वा याहि मादानां तायि उपनो हा हा ओ वा राजिभिः सुतां औ वा ओहोति दा उपनो हा ओ हा राजिभिः सुतां याहि मधा नाम बाताद उपनो हा राजीवान हाजी राधा राजीभा ओ वा सुतं ग्राष्ठा इष्टाहोत्राः इन्द्रं वृथो ध्वारादि आच्छामोभो धियो अर्हाजीषा इष्टाहोत्राः आसृक्षाः इन्द्रं वृथा तो राजी आच्छाभ्र प्रियो अर्हादिताः ते उदतिर्निधि अहमिद्धाजि पितुः पराजि मे दामृतस्य चक्रः आहं सूर्या इवाः होयि जनि होयि होयि औ हो औ ओ वा समु वा अश्विनोऽस्तिर्मोर्ध्व करतल करपृष्ठाभ्यां नमः। हरे ಶ್ರೀನಿವಾಸ ಶ್ರೀರಾಮಚಂದ್ರಾಯ ನಮಃ. ಶ್ರೀರಾಮಚಂದ್ರನ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆನಂದವನ್ನು ಉಂಟು ಮಾಡುತ್ತಾ ಅತ್ಯಂತ ಶುದ್ಧವಾದಂತಹ ಸುಸ್ವರದಿಂದ ವೇದ ಮಂತ್ರಗಳ ಪಠಣವಾಗ್ತಾ ಇದ್ದರೆ ತನ್ಮಧ್ಯದಲ್ಲಿ ಜಗದೊಡೆಯನಿಗೆ, ಶ್ರೀರಾಮಚಂದ್ರನಿಗೆ, ಸೀತಾದೇವಿಗೆ, ಲಕ್ಷ್ಮಣಸ್ವಾಮಿಗೆ, ಹನುಮಂತ ದೇವರಿಗೆ ಎಲ್ಲರಿಗೂ ಕೂಡ ಭಕ್ತಿಯಿಂದ ಪುಷ್ಪಗಳನ್ನು ಸಮರ್ಪಿಸುತ್ತಾ ಆರಾಧನೆಯನ್ನು ಮಾಡ್ತಾ ಇರತಕ್ಕಂತಹ ದೃಶ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಕೇದಿಗೆ ಹೂವನ್ನು, ಮಲ್ಲಿಗೆಯ ಹೂವನ್ನು, ಗುಲಾಬಿ ಹೂವನ್ನು, ಕನಕಾಂಬರಿ, ಸುಗಂಧರಾಜ, ಹೀಗೆ 10 ವಿಧವಾಗಿರ್ತಕ್ಕಂತಹ ಪುಷ್ಪಗಳನ್ನು ಹಾಗೂ ತುಳಸಿ ಪತ್ರ, ಬಿಲ್ವ, ಜಾಜಿ, ಜಾಪತ್ರಿ ಅನ್ನತಕ್ಕಂಥ ಇವೇ ಮೊದಲಾಗಿರ್ತಕ್ಕಂತಹ 6 ಪತ್ರಗಳನ್ನು ಜಗದೊಡೆಯನಿಗೆ, ಸೀತಾದೇವಿಗೆ, ಶ್ರೀ ಲಕ್ಷ್ಮಣಸ್ವಾಮಿಗೆ ಸಮರ್ಪಣೆ ಮಾಡಿರ್ತಕ್ಕಂತಹ ದೃಶ್ಯವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ದೇವಾಲಯ ಒಂಟಿಮಿಟ್ಟ, ಅಲ್ಲಿಂದ ನೇರ ಪ್ರಸಾರವನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದೇವೆ. ಇಂತಹ ಶುಭ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ನಾವೆಲ್ಲರೂ ಕೂಡ ಭಾಗಿಗಳಾಗಿದ್ದೇವೆ ಅಂತಂದರೆ ಅದು ಆ ಭಗವಂತನ ಸಂಕಲ್ಪ, ನಾವು ಮಾಡಿಕೊಂಡಿರ್ತಕ್ಕಂತಹ ಪುಣ್ಯದ ಫಲ. ವೇದ ಮಂತ್ರಗಳನ್ನು ಪಠಿಸ್ತಾ ಇದ್ದಾರೆ. ಆ ವೇದ ಮಂತ್ರಗಳ ಪಠಣದ ಮಧ್ಯದಲ್ಲಿ ಜಗದೊಡೆಯನ ದಿವ್ಯವಾಗಿರ್ತಕ್ಕಂತಹ ಪುಷ್ಪಯಾಗ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇದೆ. रूपाणि प्रतिमुञ्चते कविः प्रासावीत् भद्रं विपदे। चतुष्पदे विनाकमज्ञस्सवितावरेण्यो न प्रजानमुषसो विराजति। मनसा विरूपे धापयते सुमेककंसमीति। यावाक्षामा रुक्मो अन्तर्विभाति देवा अग्निं धारयन्द्र विनोदाः। सोमात्मा मदे धनोर्वामदेव्यं बृहद्दन्तरे भक्षो यज्ञयज्ञयं वक्षागस्यङ्गानि जयाश्च भायियोगं श्रीनामा तां दिवं गच्छ समव्रता अग्नि। सहस्रिणोर्निर्मूर्धा त्वामग्ने पुष्करादधि अपोज्जज्ञः समिधा जनानां पृथुधेन्निवाजति मुषासं मा यक्वा इव प्रवजामुच्यहाना प्रभानवशृष्वते नागमत्था अवोचामकवजे मेध्याजवजो मन्दार वृषभाजवृष्णे गविष्ठिरो नमसा स्तोममग्नो दिवि वरुक्म मुरुव्यञ्जमश्वेत अबोधिहोता जगथा च देवानोर्ध्व अग्निः सुमना प्रादवस्थात् समिद्धस्य ऋषददृशिपाजो महान् अस्तमसो निरमोधि जनस्य गोपा अजनिष्ठ जागृभिरग्निः सुतक्ष सुविता जनभ्यसे घृतप्रतीको बृहतादिविस्पृशा आद्यमद्यभाति भरतेभ्यः पामग्ने अङ्गिरसो गुहाहितमन्वमिन्द शिश्रिजानं वने वने सजाजसे मध्यमानस्तः महत्त्वामाहुसहस्तुभ्यमङ्गिरः तुभ्येदमग्ने मधुमत्तमं वनस्तुभ्यं मदस्तुभ्यं मनीषा यमस्तुजगुं हुते वाङ्गिरस्सिन्धिमिवावनीर्बहिरावृणन्ति तवसा वर्धयन्ति च सगुं समिद्युवसे वसन्नग्ने विश्वा आन्यर्जान् इडस्तते समिध्यसे स नो वसून्याभरा अग्निं वः पूर्जं गिरा देवमीडे वसूनां सपर्जवः पुरप्रियं मित्रं नक्षे एतसाधसं त्वाञ्चित्रश्रवस्तमवहन्ते विक्षुजन्तवः ज्योतिष्केशं पुरप्रियाग्ने हव्याढ ओढवे आते अग्नि धीमहि द्युमन्तं देवाजरं यद्धस्याते पनीयसि समिद्धीतजति विभीषग्रस्तोतृभ्या आभरा अग्निन्तं मन्ये यवसुरस्तञ्जन्ते धेनवः अस्तमर्वन्त आशवोऽस्तन्निध्यासो वाजिना इषग्रस्तोतृभ्या आभरा तो अग्निर्यवसर्गृणे जञ्जमाजन्ते धेनवः समर्वन्तो रघुध्रुवः सकं सुजातासः जग्गुस्तोतृभ्या आभरा तेनावो अग्निर्नमसोर्ज न पातमाहुवे प्रियञ्चे तिष्ठमरतिग्रस्मध्वरं स्वध्वरं विश्वस्य दूतममृतं ममग्ने गृहपतिस्त्वगुं होता नो अध्वरे पुम्बोता विश्ववारप्रचेता यक्षिवेश च वार्यं मा देवो भो द्रविनोदा पूर्णां विवष्ट्यासि जम्मा उद्वासिञ्जद्धूपवृणध्वमादिद्वो देव ओहते अग्ने वाजस्य गोमता ईशानः सहसो जः अस्मे धेहि जातवेदो महिष्वः स इधानो वसुः कविरग्नि रीडेन्यो गिरा रेवदस्मभ्यं बुर्वणीगदीदिः क्षपो राजन् तत्मना आग्नेवस्तो ऋतोषसः सतिग्मगम्भरक्षसोदः प्रति अग्नेतमध्यास्पन्नस्तोमैः क्रतुन्न भद्रगुंहुतिस्पृशं मा वृद्ध्यामाता ओहैः। धाक्यग्ने कृतो भद्रस्य दक्षस्य साधोः रथिर्तस्य बृहतो बभूथ आभिष्टे अत्यगीर्भिर्गृणन्त अग्नेदाशे मा ते दिवोणस्तनजन्तशुष्मैः अग्निकुम्भोतारं मन्ये दास्मन्तं वसुगुं सोणकुं सहसो जातवेदसं विप्रन्न जातवेदसं य ऊर्ध्वजास्मध्वरो देवो देव स्याकृपा घृतस्य विभ्राष्टिमनशुक्रशोचिषः याजुह्वानस्य सर्पिषः अगुंसुदिशरभिद्यन् देवगुं सवितारमग्नेत्मन्नो अन्तमः अधाह्यग्न एवाह्यग्ने आयाहि सुषुमाहिता इन्द्रसोमं पिबा इमं एतं बर्हिस्ततो मम आत्वा ब्रह्मजुजा हरिवहतामिन्द्र केशिना उपब्रह्माणि न शृणु ब्रह्माणस्त्वावनञ्जुता सोमपामिन्द्र सोमिनः सुतावन्तो हवामहे अभित्वा जोरणो नमो रुद्धा इव धेनवः ऐशानमस्य जगतः स्वद्युषमीशानमिन्द्र तत्पुरुषः न त्वावम् अन्यो दिव्यो न पार्थिवो न जातो न च निश्यते वाजन्तामघवन्निन्द्र वाजिनो हवामहे स्वामिभ्य हवामहे साता वाजस्य कारवः स्वामिभ्य हवामहे साता वाजस्य कारवः तां वृत्तेऽस्मिन् रसत्पतिन्नरस्माङ्गाष्ठात् पर्वतः तत्पन्नश्चित्रवज्रहस्तधृष्टिजान अहस्तवानो अत्रिवः रामस्मगुं रथ्यमिन्दसङ्गिरसत्रावासं न जिज्ञुषे गजानश्चित्र आभुवधूति सदावृत सखा अजाततिष्ठजा वृता कस्मा सत्त्वमतानां मगं हृष्टा मत्सदन्धसः कृथाचिदारुजेवधो अभीषुणस्तकी नाम विचाचरितॄणां शतं भवास्तूतिभिः जज्ञाजज्ञावो अग्नजे गिरा गिरा च दक्षसे प्रप्रवजममृतं जातवेदसं वृजं मित्रन्न सगुं ऊर्ध्वो न पातकं सहिनायमस्मजुर्धाधेम अभ्यवादजे भुवत्वादे सविता भुवत्पृथा उत त्राता अनूनां भूनां पत्नी ए प्रथमे जोम भूनां पत्नी ए प्रथमे जमाधारन्धा आन्नेत्रेजनित्यो ओ तत्प्रजानां एका सती बहुघोषोऽभ्यो ओच्छादीर्नात्मन्दरजा सर्वमन्यत कोऽधिराजो मिथुनत्वं प्रवेदर्तोऽन्तो अस्यात् स उवेदरूपं दोहान्तो वेद कथिता विदुग्धा कथिता मानि कथिजे विभाषाः यमेव साजा प्रथमाभ्यो सत्सात्स्वा आन्तश्चरति प्रविष्टान् मधोर्पिमाजनभगज्जनित्रे महिमानः सचन्ते छन्दस्वती उषसोऽपि पिशाने समानै योनिमनुसञ्चरेते चूर्त्यपत्नी विचारतः प्रजानति केतुमति अजरे भूरिरेतसो हृदस्य बन्धामनुतिस्र आगुस्तजो घर्मासो अनुरेतसागुः प्रजामेका जिन्वद्योर्जमेका आक्षत्रमेका रक्षित देवजूनां चतुष्टोममदधात्याधुरीजा यज्ञस्य भक्ता ऋषयो भवन्ति गायत्रीं दृष्टभं जगतीं विराजमर्ति इन्द्राणां पराभरं निदं पञ्चभर्धाता विदधा इदं तासागस्परजनजं पञ्चपञ्चा ताजा वदन्ति प्रजवेन पञ्चनाना रूपाणि कृतवावसानाः। उदस्य धामं प्रथमाभ्योदस्य महिमानं बिभर्ते सूर्यस्यैका जरदनिष्कृतानि धर्मस्यैका सपदैकान्नियच्छते गग्वस्य जामन्यमानो वा आगामहं वो अस्य दक्षाजसेवः समानजन्मा क्रतुरस्तेकः सर्वः सर्वा विजरत प्रजानन् भूजास्पदे सुमतो विश्ववेद आट्ठाप्रतिष्ठामविदो हिगाधम् सत्यं वदन्तेर्महिमानमापान्यावो अन्यामहिमा प्रयुक्ता पृषद्विधाना समना पुरस्था आत्प्रजानते नाममुषा अजासीत् ब्रह्मत्विसत्तमसा देवसत्त्वानभिवहन्ति विश्ववाराज्यभात पञ्चभ्युष्टेरनुपञ्चदोहागान् पञ्चनाम्ने तवोनुपञ्च दोगुस्तन्वते कवचः प्रजानतेर्मध्ये छन्दसः परिजन्ति भास्पतेः ज्योतिष्मते प्रतिमुञ्चते नभो देवीरात्रे गोर्जस्य कृतानि विपश्यन्ति बसवो जायमानानानारूपा मातृत्य उपस्थे धमाहव्यवादसाधेनरभोज्यमे तानः दुहा उत्तरामुत्तरागुं समाम्मा। ॐ नमो नमो नाथ नमो नमस्ते नमो नमो राम नमो नमस्ते पुनः पुनस्ते चरणारविन्दं नमामि नाथेति नमन्सरे मे। किं वर्णयामः परमं प्रसादं किं वर्णयामः परमं प्रसादं सीतापतेस्तत्र हरिप्रबर्हे मुञ्चन्महीं नित्यनिषेवणार्थं स्वात्मानमेवैष ददौ यदस्मै प्रेष्ठो न रामस्य बभूव तस्मान् न रामराज्ये सुलभं च किञ्चित् तत्पादसेवारतिरेष नैच्छत् तथापि भोगाननु सा विरक्तिः। श्रीरामचंद्राय नमः। ಕೋದಂಡರಾಮಸ್ವಾಮಿನೇ ನಮೋ ನಮಃ. ಆಂಧ್ರ ಪ್ರದೇಶದ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಆನಂದವನ್ನು ಉಂಟು ಮಾಡತಕ್ಕಂತಹ ಏಕಶಿಲಾ ನಗರ ವಾಸಿಯಾಗಿರತಕ್ಕಂತಹ ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ಬ್ರಹ್ಮೋತ್ಸವವನ್ನು ನಾವೆಲ್ಲರೂ ಕೂಡ ನೋಡಿದ್ದೇವೆ. ಅದರ ಅಂಗವಾಗಿಯೇ ಕಟ್ಟ ಕಡೆಯದಾಗಿ ಪುಷ್ಪಯಾಗ ಅನ್ನತಕ್ಕಂತಹ ಒಂದು ಉತ್ಸವವನ್ನು ಹಮ್ಮಿಕೊಂಡು ಪೂರ್ಣಗೊಳಿಸ್ತಕ್ಕಂತಹದ್ದು, ಎಲ್ಲರಿಗೂ ಕೂಡ ಆನಂದ ಅನ್ನುವಂತಹದ್ದು ಉಂಟಾಗಲಿಕ್ಕಾಗಿ ಪುಷ್ಪಗಳನ್ನು ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಿಸಿ ಆನಂದವನ್ನು ಎಲ್ಲ ಕಡೆಯಲ್ಲಿ ಪ್ರಸಾರ ಮಾಡತಕ್ಕಂತಹದ್ದು. ಪುಷ್ಪಗಳನ್ನು, ಪತ್ರವನ್ನು, ಫಲಗಳನ್ನು ಹಾಗೂ ನೀರನ್ನು. ಪತ್ರಂ ಪುಷ್ಪಂ ಫಲಂ ತೋಯಂ ಯೋ ಮೇ ಭಕ್ತ್ಯಾ ಪ್ರಯಚ್ಛತಿ. ಭಕ್ತಿಯಿಂದ ಪತ್ರ ಪುಷ್ಪ ಫಲ ತೋಯಾದಿಗಳನ್ನು ಕೊಡ್ತಕ್ಕಂತಹದ್ದು, ಸ್ವಾಮಿಗೆ ಸಮರ್ಪಿಸ್ತಕ್ಕಂತಹದ್ದು. ಏನು ಕೃಷ್ಣ ನಮ್ಮೆಲ್ಲರಿಗೂ ಗೀತೆಯಲ್ಲಿ ತಿಳಿಸಿದ್ದಾನೋ ಅದೇ ರೀತಿಯಾಗಿ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ನಮ್ಮೆಲ್ಲರ ಪರವಾಗಿ ಅರ್ಚಕವರೇಣ್ಯರು ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಶ್ರೀ ಪುಷ್ಪಯಾಗ ಅನ್ನುವಂತಹ ಕಾರ್ಯಕ್ರಮವನ್ನು ಹಮ್ಮಿಕೊಂಡು ಕೋದಂಡರಾಮಸ್ವಾಮಿಗೆ, ಸೀತಾದೇವಿಗೆ, ಲಕ್ಷ್ಮಣಸ್ವಾಮಿಗೆ, ಹನುಮಂತ ದೇವರಿಗೆ ಎಲ್ಲರಿಗೂ ಕೂಡ ಅದೊಂದು ಪರಿವಾರ, ಅದ್ಭುತವಾದಂತಹ ಪರಿವಾರ. ಅವರಿಗೆಲ್ಲರಿಗೂ ಕೂಡ ಅದ್ಭುತವಾದ ರೀತಿಯಲ್ಲಿ ವೇದ ಮಂತ್ರಗಳ ಪಠಣದ ಮಧ್ಯದಲ್ಲಿ ಪತ್ರ ಪುಷ್ಪ ಫಲತೋಯಾದಿಗಳ ಸಮರ್ಪಣೆ, ಅದರಲ್ಲಿ ಕೂಡ ನಾವೆಲ್ಲರೂ ನೋಡ್ತಾ ಇದ್ದೇವೆ 2.5 ಟನ್ಗಳಷ್ಟು, ಅಂದರೆ ಅಷ್ಟು ಭಾರವಾಗಿರ್ತಕ್ಕಂತಹ ಪುಷ್ಪಗಳನ್ನು ಹಾಗೂ ಪತ್ರಗಳನ್ನು ಜಗದೊಡೆಯನಿಗೆ ಶ್ರೀರಾಮಚಂದ್ರನಿಗೆ ಸಮರ್ಪಣೆ ಮಾಡಿರ್ತಕ್ಕಂತಹದ್ದು. ತಿರುಮಲ ತಿರುಪತಿ ದೇವಸ್ಥಾನದ ಅನುಬಂಧವಾಗಿರ್ತಕ್ಕಂತಹ ಅದರ ಅಧೀನಕ್ಕೆ, ಅದರ ಆಡಳಿತದ ಅಧೀನದಲ್ಲಿರ್ತಕ್ಕಂತಹ ಈ ಒಂಟುಮೆಟ್ಟ ಶ್ರೀರಾಮಚಂದ್ರನ ದೇವಾಲಯ ಏನಿದೆ, ಕೋದಂಡರಾಮಸ್ವಾಮಿಯ ದೇವಾಲಯ ಅತ್ಯಂತ ಪ್ರಾಚೀನವಾಗಿರ್ತಕ್ಕಂತಹದ್ದು. ಅಂತಹ ಆ ದೇವಾಲಯದಲ್ಲಿ ಸ್ವಾಮಿ ಕೆಂಪು ಬಣ್ಣದ ಕಲ್ಲಿನಲ್ಲಿ ಕೆತ್ತಲ್ಪಟ್ಟಿರ್ತಕ್ಕಂತಹವನು. ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದಂತಹ ಮೂರ್ತಿಯನ್ನು ವೀಕ್ಷಿಸ್ತಾ ಇದ್ದರೆ ಮನಸ್ಸಿಗೆ ಅದ್ಭುತವಾದ ಆನಂದ ಅನುಭವ ಅನ್ನುವಂಥದ್ದಾಗ್ತಾ ಇರ್ತದೆ. ಅಂತಹ ಆ ಸ್ವಾಮಿಯ ನಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಯಾವಾಗಲೂ ಕೂಡ ಜ್ಞಾನವನ್ನು ನೀಡುತ್ತಾ, ಮನಸ್ಸಿಗೆ ಮುದವನ್ನು ನೀಡುತ್ತಾ, ಅನುಗ್ರಹವನ್ನು ಮಾಡ್ತಾ, ಭಗವಂತನ ತತ್ವಜ್ಞಾನವನ್ನು ನೀಡ್ತಾ ಇರುವಂತಹ ತಾಯಿ ಲಕ್ಷ್ಮೀ ಸ್ವರೂಪಳಾದಂತಹ ಸೀತಾದೇವಿ ತತ್ವಜ್ಞಾನವನ್ನು ನೀಡುತ್ತಾ ಲೋಕದಲ್ಲಿ ತತ್ವವನ್ನು ಪ್ರಚಾರ ಮಾಡ್ತಾ ಇರತಕ್ಕಂತಹ ಲಕ್ಷ್ಮಣ ಸ್ವಾಮಿ ರಾಮಾನುಜರಾಗಿ ಲೋಕದಲ್ಲಿ ತತ್ವ ಪ್ರಸಾರವನ್ನು ಮಾಡಿರ್ತಕ್ಕಂಥವರು ಶೇಷದೇವರು. ಅಂತಹ ಆ ಶೇಷಾವತಾರಿಯಾಗಿರ್ತಕ್ಕಂಥವರು ಜ್ಞಾನ ಬೇಕು ಅಂತಂದರೆ ಶೇಷದೇವರನ್ನು ಆಶ್ರಯಿಸಬೇಕಂತೆ. ವಿಶೇಷವಾಗಿ ಲೋಕಕ್ಕೆ ಜ್ಞಾನವನ್ನು ನೀಡ್ತಕ್ಕಂತಹ ಮಹಾನುಭಾವರು ಅವರೆಲ್ಲರಿಗೂ ಕೂಡ ಮೂಲ ಪುರುಷನಾಗಿರ್ತಕ್ಕಂಥವನು, ಎಲ್ಲರಲ್ಲಿಯೂ ಕೂಡ ಜ್ಞಾನದ ಭಂಡಾರವನ್ನು ಇಟ್ಟಿರ್ತಕ್ಕಂಥವನು ಸ್ವಾಮಿ ಶ್ರೀರಾಮಚಂದ್ರ. ಅಂತಹ ಸ್ವಾಮಿಯ ದಿವ್ಯವಾದಂತಹ ಉತ್ಸವ ನಡೀತಾ ಇದೆ. ವೀಕ್ಷಿಸಿದಂಥ ನಾವೆಲ್ಲರೂ ಕೂಡ ಧನ್ಯ ಜೀವಿಗಳು. ಸರ್ವೇ ಜನ ಸುಖಿನೋ ಭವಂತು. ವಿಷ್ಣೋರ್ಯ ಪರಮಂ ಪದೋ ಪರ್ಯಾಪ್ಯಾನಂದರಾಯಾಯ ಸರ್ವಸ್ತೋಮೋದಿರಾತ್ರ ಉತ್ತಮಮಹದ್ಭವತಿ ಸರ್ವಸ್ಯಾಪ್ತಿ ಸರ್ವಸ್ಯ ಸರ್ವಮೇವ ತೇನಾಪ್ನೋತಿ ಸರ್ವಂ ಜಗತಿ. ರಾಜಾಧಿರಾಜಾಯ ಪ್ರದಕ್ಷಿಣಾಹಿನೇ ನಮೋ ವಯಂ विद्महे सीतावल्लभाय धीमहि तन्नो रामचन्द्रः प्रचोदयात्।